भगवान् श्रीरामकृतं शम्भुस्तुतिः। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावम्, नमामि रुद्रं प्रभुं चयं तं, नमामि शर्वं शीर्षा नमामि। नमामि देवं परमव्ययं तमुमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपम्, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियं जयं तं, नमामि नित्यं शरं शरं तं। नमामि चिद्रूपं मेयभावं त्रिलोचनं तं, शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारं विद्युतानां, नमामि सोमेशमुमेशमाधवो। नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयतितं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपाणि बहूनि दत्ते। यो विश्वगोप्ता सदसत्प्रणेता, नमामि तं विश्वं पतिं नमामि। यज्ञेश्वरं तं प्रति व्यक्तव्यं तथागतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वनमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरं नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमिषमीड्यमाधवं देववरं नमामि। नमाम्यजादिशकुन्दरादिसुरासुरैरचितपादपद्मम्। नमामि देवी मुखवादनानां वीक्षातमक्षित्रितयं ऐच्छत्। पञ्चामृतैर्गन्धसुधुमद्वीपे विचित्रपुष्पैर्विविधैश्च मन्त्रे। अन्नप्रकारेण सकलोपचारेण सम्पूजितं सोममहं नमामि। श्रीब्रह्मपुराणे त्रयोदशाधिकशततमाध्यायान्तर्गतं श्रीरामकृतं शिवसूत्रं समाप्तम्।